मूकपञ्चशती मन्दस्मितशतकम् श्लोकास् 61-70। यान्ति लोहितिमानमभ्रतटिनी धातुच्चटाकर्दमैः भान्ति बालगभस्तिमालिकिरणैर्मेघावळी शारदी बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षी स्मितरोचिषा समदशा मारोढुमाकाङ्क्षते। श्रीकामाक्षि मुखेन्दुभूषणमिदम् मन्दस्मितं तावकम् नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मताम् शीतं देवि तथा यथा हिमजलम् सन्तापमुद्रास्पदम् श्वेतं किञ्च तथा यथा मलिनताम् दत्ते च मुक्तामणिः। त्वन्मन्दस्मितमञ्जरीं प्रसृमराम् कामाक्षि चन्द्रातपम् सन्तसं ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते। अस्माकं न दुनोति तापमधिकम् दूनोति नाप्यान्तरम् ध्वान्तं तत्खलु दुःखिनो वयमपि केनेति नो विद्महे। नम्रस्य प्रणय प्ररोह कलह छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणे कामाक्षि रागेण ते बन्दूकप्रसव श्रियं जितवतो बंहीयसीं तादृशीं बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्ना वयस्यायते। मुक्तानां परिमोचनं विदधतस् तत्प्रीतिनिष्पादिनी भूयो दूरत एव दूतमरुत तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतम् तद्दूरतां जग्मुषी कामाक्षी स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते। श्रीकामाक्षि तव स्मितद्युतिजरी वैदग्ध्यलीलायितम् पश्यन्तोऽपि निरन्तरं सुविमलम् मान्या जगन्मण्डले लोकं हासयितुं किमर्थमनिशम् प्राकाश्यमातन्वते मन्दाक्षं विरहय्य मङ्गलतरम् मन्दारचन्द्रादयः क्षीराब्देरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षिवलक्षिमोदयनिदे किञ्चिद्विदां ब्रूमहे। एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ तु सततम् लक्ष्मीं च वागीश्वरीम्। श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे। कम्पातीरकुटुम्बजङ्क्रमकला चुञ्चूनि चञ्चूपटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वते। शैत्यप्रक्रममाश्रितोऽपि नमताम्
जाड्यव्रतां दूनयन् नैर्मल्यं परमं गतोऽपि गिरिशम् रागाकुलं चारयन् लीलालापपुरःसरोऽपि सततम् वाचम्यमान् प्रीणयन् कामाक्षी स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते श्रोणी चञ्चलमेखलामुखरितम् लीलागतम् मन्तरम् भ्रूवल्लीचलनम् कटाक्षवलनम् मन्दाक्षवीक्षाचलम् यद्वैदग्ध्यमुखेन मन्मथरिपुम् सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततम् तस्मै नमस्कुर्महे श्रीमात्रे नमः।